श्री श्री चण्डी महत्त्वम् यथाश्वमेधः क्रतुषु देवानां च यथा हरिः स्तवानामपि सर्वेषां तथा सप्तशतीस्तवः महत्त्वं भगवत्वास्ता पुराणादिषु कीर्तितं पठित्वा शृणुयाद्वापि सर्वकामसमृद्धये मकारादिनुकारन्त मनुः परमदुर्लभः सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकम् पशुपुष्पार्घ्यधूपैश्च गन्धदीपैस्तत्त्वमयः विप्राणां भजनैर्होमैः प्रोक्षणीयैरहर्निशाम् अन्नैश्च विविधैर्भोगैः प्रदानैर्वत्सरेण जा प्रीतिर्मे क्रियते तस्मिन् सकृत्सु चरिते श्रुते वाचोकः पूजितो येन प्रसन्नातस्य देवता ज्ञात्वा सर्वसमाप्तिं च पूजयेद्वाचकं बुधः आत्मानमपि विक्रीय य इच्छेत् सफलं कृतम्।